इयम् आकाशवाणी देहली वर्तते। संस्कृतसौरभम् इति कार्यक्रमे तत्र भवतीनां च स्वागतम्। अहम् अस्मि प्रोफेसर अशोक थपलियालः। अद्य साक्षात्कारवार्तायां विषयो वर्तते वेदेषु सन्निहितानि वैज्ञानिकतत्त्वानि इति। मया सह अत्र समुपस्थिताः सन्ति वाग्देवी समुपासकाः, परमवैदिकाः, सुप्रसिद्ध संस्कृतकवयः, साहित्यादि विविध शास्त्र निष्णाताः, नवदेहलीस्थस्य श्री लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विश्वविद्यालयस्य प्रोफेसर भागीरथीनंद महोदयाः। महोदयाः, भवतां कार्यक्रमेऽस्मिन् हार्दं स्वागतम्, अभिनन्दनम्, अभिवन्दनं च। धन्यवादः। भवन्तः जानन्ति एव यद् वेदा अस्य विश्वस्य प्राचीनतमः साहित्यिककृतयः सन्ति। ज्ञानाद्यर्थे विद् धातोः वेद शब्दो निष्पन्नो भवति। अतः वैदिकवाङ्मये विश्वस्य समग्र ज्ञानं निहितम् अस्तीति भारतीयानां मतं वर्तते। अतः कथितम् अस्ति न वेदशास्त्रात् अन्यत्तु किञ्चित् शास्त्रं हि विद्यते, निःसृतं सर्वशास्त्रं तु वेदशास्त्रात् सनातनात्। सम्प्रति साइंस इति कथनेन विज्ञान शब्दस्य संकुचितार्थः स्वीकृते जनैः। भौतिक प्रयोग माध्यमेन यत् सिद्ध्यति तदेव विज्ञानस्यान्तर्गतम् इति आधुनिकानां मतम्। अनेन यानि तत्त्वानि भौतिक प्रयोग माध्यमेन सिद्धानि सन्ति तानि वेदेषु सन्ति न वय इति प्रश्नः सर्वदा एव उपस्थाप्यते आधुनिकैः। अतः कार्यक्रमे अस्मिन् विषये परिचर्चां कुर्मः। आदिकालात् एव आकाश निरीक्षणात् सृष्टि विषये मानवस्य मनसि सततं जिज्ञासा समुत्पन्ना। कुत आयाता इयं विसृष्टिः, कः अस्याः सृष्टेः सञ्चालकः इत्यादयः। आधुनिक वैज्ञानिकाः अपि निरन्तरं सृष्टेः रहस्य ज्ञानार्थं प्रयासरताः सन्ति। अतः सृष्टि प्रक्रिया विषये वैदिक चिन्तनं किञ्चित् उपस्थापयन्तु आचार्याः। धन्यवादः अशोक महोदयाः। भवद्भिः अत्यन्तं रमणीयः प्रश्नः पृष्टः। यः प्रश्नः इदानीम् अत्यन्तं प्रासङ्गिकः वर्तते। यत्र वयम् आधुनिकतायां सम्प्रति स्मः तत्र प्राचीनतायाः अपि अन्वेषणं स्यात्। किमर्थमित्युक्ते न हि अतीतं विना न हि पुरातनतां विना आधुनिकता अग्रे सरति, अथवा आधुनिकतायाः मूला भित्तिः प्राचीनतायामेव वर्तते। सृष्टि प्रक्रिया विषये यद् भवद्भिः पृष्टं, यदत्र जिज्ञासितं तत्र एवं कथयितुं शक्यते यत् सम्पूर्णं नासदीय सूक्तं ऋग्वेदस्य एव सृष्टि प्रक्रिया परकम्। सृष्टि प्रक्रिया शब्देन एतद् अस्माभिः अवश्यमेव ज्ञातुं शक्यते, नाम काचित् नवीना सर्जना अथवा सर्जनायाः या प्रक्रिया या परंपरा। वस्तुतः अत्र प्रश्नः उदेति किमु असतः सद्भावः भवति, अभावस्य भावः आयाति, अथवा कस्यचन पूर्वस्थितस्य उत्पत्तिः भवति इति प्रथमा जिज्ञासा भवति। अत्र डाल्टन महोदयः, यदि आधुनिक विज्ञानं वयम् अनुसरामः, डाल्टन महोदयः वदति यत् आणविक सिद्धान्तः एटमिक एनर्जी इति अनुसारेण पदार्थस्य नाशः न कदापि भवति, पदार्थस्य अनन्तता अनादिता च सिद्धा भवति। पुनः गतिशीलता गतिहीनतयोः कारणात् उत्थानं पतनं सर्जनं संहारः इति भवन्ति। अतः एतादृशस्थले पदार्थानां जगतः वा आंशिक निर्माणम् आंशिक ध्वंसश्च सम्भवतः। इतः स्पष्टं भवति यत् कस्यचन नवीनस्य सर्जना न भवति, अवश्यं तस्य पुरातन सत्ता भवति, तस्मात् तस्य विस्तारः भवति। एतत् प्रमाणीकुरुते अस्माकं श्रीमद् भगवद्गीता। भगवद्गीता एतद् वदति नाशतो विद्यते भावो नाभावो विद्यते शतः, अर्थात् असतः भावः न भवति, अर्थात् पूर्वं यः नास्ति तस्य परस्तात् उत्पत्तिः न भवति, अपि च यः वर्तते सम्प्रति, यद् वस्तु सम्प्रति वर्तते तस्य परस्तात् कदापि अभावः नास्ति। एतेन इदं प्रतीयते यत् कस्यचन नवीना सर्जना नैव भवति, अपितु पूर्वतनस्य कस्यचन वस्तुनः सत्तामात्रेण विद्यमानत्वात् तस्याः सत्तायाः परिवर्तनं परिणमनं परस्तात् भवति। एतदेव प्रमाणी कुर्वन् वेदः अस्मान् उपदिशति। को अद्धा वेद कैः प्रावोचत् कुत आजाता कुत इयं विसृष्टिः अर्वाग् देवा विसर्जनेनाथा को वेद
यत् आबभूव इति अयं मन्त्रः ऋग्वेदस्य अस्य अयं भावः यत् यथार्थं को वा जानाति को वा ब्रूयात् इयं सृष्टिः कुतः आयाता कुतो जाता कुतश्च नाना सृष्टयः आदौ देवाः उत्पन्नाः ततः समग्रं जगत् सृष्टम्। एतेन इदं स्पष्टं प्रतीयते यत् डाल्टन् महोदयस्य यः सिद्धान्तः सः सिद्धान्त अस्माकं वैदिकीं परम्परां वैदिकं ज्ञानं सर्वथा अनुसरति। यद् वस्तु यद् तत्त्वम् अस्माकं वेदाः प्रमाणयन्ति तत्तद् वस्तु परस्तात् आधुनिककाले विज्ञानरूपेण पश्चिम सभ्यतायाः वैज्ञानिकाः आधुनिकाः विद्वांसः तदेव प्रमाणयन्ति। एतस्मात् इदं स्पष्टं प्रतीयते यत् अस्माकं मूलमेव विज्ञानं वेदेषु अन्तर्निहितं वर्तते। शोभनम् उक्तं भवद्भिः। अपि च सृष्टिः रहस्यान्वेषणे नक्षत्रविज्ञानम् उत वा ज्योतिषशास्त्रं प्राचीनकालात् एव प्रयासरतम्। यजुर्वेदे प्रज्ञानाय नक्षत्रदर्शम् इति मन्त्रः नक्षत्रविज्ञानस्य महत्त्वं सम्माननं च स्थापयति। ज्योतिषशास्त्रे ग्रहनक्षत्रादीनां गति स्थिति प्रभावादि विषये अध्ययनं क्रियते। एतेषु ग्रहनक्षत्रादिषु सूर्यः अत्यन्त महत्वपूर्णः दृश्यते। तत्र सूर्यः जगतः आत्मा कथितो वर्तते। स्वाकर्षण शक्त्या सौरपरिवारं धारयति। अयं यजुर्वेदे कथितमस्ति यत् वृषभो दाधार पृथिवीम् अर्थात् सूर्य एव पृथिवीं धारयति। महोदयाः, वेदेषु सूर्यस्य समस्त शक्तिप्रदायकत्वं कथं सिद्ध्यति इति विषये किञ्चित् ब्रुवन्तु भवन्तः। अत्यन्तम् उचितः प्रश्नः। तत्र इदानीमपि जनाः वैज्ञानिकाः एतत् जानन्ति यत् सूर्यः सकलशक्तीनाम् आधारः। एतदपि वैज्ञानिकाः आधुनिकाः प्रमाणयन्ति यत् वस्तूनां स्वकीयः वर्णः कोऽपि न भवति, अपितु सूर्यस्य प्रकाशेन वर्णः जायते परिवर्तते च। येषां मतेन सूर्यस्य किरणैः एते सम्भवन्ति। के सम्भवन्ति? तत्र आदौ तरणिः नाम आङ्ग्लभाषया यदि उच्यते कलर चेंज, प्रकाशः नाम लाइट, विश्वस्य आकर्षक दर्शनं नाम अट्रैक्टिव सीनरी, ज्योतिः नाम हीट इति एतानि सर्वाणि तत्त्वानि सूर्यमण्डले भवन्ति। सूर्यमण्डल कारणात् पृथिव्यां वस्तुषु एवं भूताः विकाराः एवं भूतानि रूपाणि परिदृश्यन्ते। तदेतत् प्रमाणयन् वदति वेदः यत् तरणिः विश्वदर्शतो ज्योतिष्कृपसि सूर्यं विश्वभावासि रोचनम्। एतेन इदं सिद्ध्यति यत् यद् वयम् आधुनिक विज्ञाने कलर चेंज, लाइट, अट्रैक्टिव सीनरी, हीट इत्यादिकं ब्रूमः तत् सर्वम् अस्माकं वैदिक विज्ञाने अपि आसीत्। ततः अनुस्यूताः एते पदार्थाः परस्तात् आधुनिक विज्ञाने समागताः। यथा तरणिः, प्रकाशः, विश्वस्य आकर्षक दर्शनं, ज्योतिः इति एते सर्वेपि पदार्थाः अस्माकं वैदिक ऋषयः प्रमाणयन्ति। एतस्मात् इदं सिद्ध्यति यत् एतत् सर्वम् अस्माकं वैदिक विज्ञानमेव यत् परस्तात् अनुस्यूतम् आधुनिक विज्ञाने। बहुशोभनम्। विश्वचक्षुरुत विश्वतो मुखम् इत्यादि वेदेषु भणितमेव। तत्र ज्योतिषशास्त्रे एव गणितशास्त्रं वर्तते। गणितशास्त्रतः सांख्यिकी, अंकगणितं, बीजगणितं, ज्यामिति, त्रिकोणमिति प्रभृतीनि सर्वाणि शास्त्राणि अंतर्भवन्ति। अतः गणितं मूर्धनि संस्थितम् इति कथनं निश्चितरूपेण सत्यमेव। तर्हि किमु तादृशं किमपि विशिष्टं निदर्शनं समुपलभ्यते वेदेषु येन वयमिदं स्वीकर्तुं शक्नुमः? अवश्यमेव। भवन्तः पश्यन्तु, अस्माकं जीरो नाम शून्यम् अस्माकं वैदिक विज्ञानस्य वैदिक गणितस्य अवदानम्। अन्यत्र न कुत्रापि शून्यस्य सत्ता न स्वीक्रियते। इदमेव अस्माकम् अवदानम् आधुनिक विज्ञानाय। अपि च यत् केमिस्ट्री, यत् फिजिक्स, यत् जियोलॉजी, यत् जियोमेट्री इत्यादिकं सर्वम् अस्माकं वैदिक विज्ञाने वैदिक शास्त्रेषु आसीत्। तत्र प्रमाणं यथा अस्माकं वैदिक ऋषयः यज्ञं कुर्वन्ति स्म। तस्मिन् यज्ञे अस्माकम् एकं शूल्यसूत्रं नामकः ग्रन्थः वर्तते। तत्र यज्ञवेदी ईदृशी स्यात्, तत्र एतादृशं परिमाणं दैर्घ्यं स्यात्, तस्य प्रस्थः एतादृशः स्यात्, इयती तस्य मात्रा स्यात् इति सर्वं सूत्रमेव प्रमाणयति। किञ्च अस्माकं वैदिक ऋषीणाम् इदं प्राधान्यम्, इदं वैशिष्ट्यम् आसीत् यत् ते इतः एव नाम धरित्र्यामेव उपविश्य इतः अपरस्मिन् स्थले विद्यमानः पर्वतः कियत् दूरे वर्तते इति ते स्पष्टम् एव इतः स्वचक्षुषा ज्यामितिक पद्धति द्वारा गणयितुं शक्नुवन्ति स्म।
अपरं च यः रसपदार्थः, रसायनं केमिस्ट्री नाम रसायनं, रसायनविज्ञानं रासायनिकविज्ञानं, यः रसपदार्थः स च पदार्थः अस्माकं शरीरे वर्तते, पुनः तानि एव तत्त्वानि बहिः पृथिव्यामपि वर्तन्ते। अतः एतेषां सर्वेषामेव यद्यद् वैशिष्ट्यं, यद्यत् या या अवधारणा, यद्यत् तत्त्वं तत् सर्वमेव वर्तते। अपरं च न्यूटन् महोदयः एतत् प्रमाणयति यत् सूर्यस्य सप्तवर्णाः प्रमाणीकरोति। एकस्मिन् दिने न्यूटन् महोदयः स्वकक्षे उपविश्य वातायनमार्गेण रन्ध्रं कृत्वा सूर्यस्य किरणान् प्रावेश्य इदं परीक्षितवान् यत् सूर्यस्य सप्तवर्णाः भवन्ति। के ते वर्णाः? आङ्ग्लभाषया वायोलेट्, इण्डिगो, ब्लू, ग्रीन्, येलो, ऑरेंज, रेड्। तदेव अस्माकं वेदः प्रमाणयति यत् सूर्यस्य सप्तवर्णाः। अन्यशब्दैः वेदाः प्रमाणयन्ति, नाम सूर्यस्य सप्त रश्मयः, सप्त किरणाः, सप्त वर्णाः, सप्त मार्गाः, सप्त तुरगाः इति एवं पृथक् पृथक् रूपेण वेदाः प्रमाणयन्ति। तत्र इदमेव तत्त्वं यत् ते सप्तवर्णाः एव सप्त अश्वाः, सप्तरथिनः, सप्त किरणाः, सप्तवर्णाः इति एवं प्रमाणम्। अवधिस्तारयन्ति सप्त सूर्यस्य रश्मयः, यत्र गावा निहिता सप्तनाम, सप्तत्वा हरितो रथे वहन्ति देवसूर्यः इति ऋग्वेदे एतादृशाः मन्त्राः अस्माकं वैदिकयुगस्य, वैदिकविज्ञानस्य सूर्यविज्ञानम् एवं भूतैः मन्त्रैः प्रमाणयन्ति। महोदयैः सुष्ठुप्रकारेण वेदेषु विज्ञानस्य मूलतत्त्वं प्रतिपादितम्। आचार्यपादः सम्प्रति आवागमनसौविध्याय हवाईजहाज प्रभृतीनां गगनचारिणां विमानानां प्रयोगः क्रियते। अत्यन्तप्राचीनकालतः भारते विमानविषये चर्चा प्राप्यते। रामायणे पुष्पकविमानस्य वर्णनमस्ति। विमाननिर्माणसन्दर्भे महर्षि भारद्वाजनिर्मितस्य वैमानिकशास्त्रस्यापि चर्चा मिलति। किं वेदेष्वपि वैमानिकशास्त्रस्य सुचिन्तनम् आसीत्? कीदृशं तस्य स्वरूपम् आसीत् इति विषये भवन्तः वैदिकचिन्तनं प्रतिपादयन्तु। साधु पृष्टं भवद्भिः। भरद्वाजमुनिः एव विमानशास्त्रस्य प्रणेता, मूलः आचार्यः। अस्माकं वेदेषु रथानां, विमानानां वर्णनं लभ्यते। रथाः आकाशम् उत्पतन्ति, आकाशे प्रवहन्ति इति एवं भूतानि अनेकानि उदाहरणानि, नाम बहूनि उदाहरणानि वेदेषु उपलभ्यन्ते। तत्र एकम् उदाहरणं भवतां पुरस्तात् अहं प्रस्तौमि, यत् सम्पूर्णं वैदिकं। तत्र कालिदासः रघुवंशे लिखति यत् क्वचित् पथा संचरते सुराणां, क्वचित् घनानां पततां क्वचिच्च, यथा विधो मे मनसोऽभिलाषः प्रवर्तते पश्य तथा विमानम्। तत्र आकाशमार्गेण रामः सीताम् आनयन् पुष्पकविमानात् अधस्तात् दर्शयति यत् पश्यतु एतानि स्थानानि कथम् अस्माकं विमानम् अतिक्रामति। यथा यथा मम मनसः अभिलाषः तथा तथा इदं विमानम् अग्रे सरति। एतस्मात् कारणात् इदं स्पष्टं भवति यत् वैदिकशास्त्रस्य, वैदिकविज्ञानस्य, वैदिकविमानशास्त्रविज्ञानस्य भूयसी प्रचुरता आसीत् तदानीन्तनसमाजे, यस्मात् ज्ञानमादाय इदानीन्तन विमानविज्ञानम् अस्माकं पुरस्तात् अन्यैः आविष्कृतम् उद्भावितम् इति उपस्थाप्यते। अन्यथा इदं विज्ञानं तु अस्माकं वैदिकमेव। साधु नमस्कारः। नमो नमः। इदानीं यावत् भवद्भिः संस्कृतसौरभम् इति कार्यक्रमान्तर्गतः वेदेषु सन्निहितानि वैज्ञानिकतत्त्वानि इति विषयः आकर्णितः। मया प्रोफेसर् अशोक थपलियालेन सह कार्यक्रमे प्रोफेसर् भागीरथी नन्द महोदयाः आसन्। मन्ये अयं कार्यक्रमः भवतां रुचिकरः स्यात्। अत्रैव अस्य कार्यक्रमस्य विरतिः।